ॐ यहिरिव भोगैः पर्येति बाहुं जयाय हेतिं परिबाधमानहस्तग्नविश्वावयुम्नानि विद्वान् पुमान् गुंसं परिपातु विश्वतः इन्द्रस्य वज्रमरुतामनेकं मित्रस्य गर्भो वरुणस्य नाभे सेमां नु हव्यधातिं जुषानुदेव रथप्रतिहव्यग्रीभाय अनेजदेकं मनसो जभेय नैन दैवाप्नुवन् पुरमरसत् तद्धावतोऽन्यां ततिष्ठा तस्मिन्नापमातरिष्वा दधाते उग्रश्च भूमेश्च ध्वान्तश्च युग्मः इमं जीवेभ्यः परिधे दधामि अर्थमेषां नो गादपरोः सरदः शतं शान्तं शाश्वतं प्रमेयम् अनघं निर्वाणशान्तिप्रदम् ब्रह्मा शम्भुफणीन्द्रसेव्यमनिशं वेदान्तवेद्यं विभुं रामाख्यं जगदीश्वरं सुरगुरुं मायामनुषं हरिं वन्देऽहं करुणाकरं रघुवरं भूपालचूडामणि नान्यस्पृहा रघुपतिहृदयस्मदीये सत्यं वदामि च भवान्खिलान्तरात्मा भक्तिं प्रक्षरघुपुङ्गवं निर्भरां मे कामादिदोषरहितं कुरु मानसं च अतुलितबलधामं स्वर्णशैलाभदेहं धनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधेशं रघुपतिप्रियभक्तं वातजातं नमामि।